तेन मादित्यानो तपश्चाचिद्वसमोऽधीत्याचिज्जुष्माणीतो अपयञ्ज्योतिरस्य आदित्यानामवसानोतनेन दक्षेमहि शर्मणा दत्तमेन नागास्ते अदितित्वे दुरास इमै यज्ञं दधतुश्रोषमाणाः इमं मे वरुणश्रुधे हवमद्या च मृणजा वामवस्युराचके मे ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः अहेणमानो वरुणेह बोधिरुषकं समानः प्रमाशीः जगद्ध आपोह यत्प्रजापते समेन पुत्रं पितरकं समातरकं ससोनद्भवत् सभवत् पुनर्मखः सत्यामोनो दन्तरिक्षकं तदुभद्रविद्मा भुवो अभवत् स अभवत् उदत्यं चित्रं सम्प्रत्नवन्नवीयसाग्ने